ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಕೊನೆಯ ಶ್ರಾವಣ ಮಂಗಳವಾರ ಈ ಬಾರಿ ತುಂಬ ವಿಶೇಷವಾಗಿದೆ ಯಾಕಂದರೆ ಇವತ್ತು ರೋಹಿಣಿ ನಕ್ಷತ್ರ ಹರ್ಷಣಯೋಗ ಹಾಗೂ ವಜ್ರಯೋಗಗಳು ಒಟ್ಟಿಗೆ ಬಂದಿವೆ ಆದಿಶಕ್ತಿ ದೇವಿ ಶ್ರೀಕೃಷ್ಣ ಅವತಾರದಲ್ಲಿ ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಅಕ್ಕ ಆಗಿದ್ರು ಅವರು ನಂದ ತಂದೆ ಹಾಗೂ ಯಶೋದೆ ತಾಯಿಯ ಮಗಳಾಗಿ ಹುಟ್ಟಿದರು ಅವರ ಹೆಸರು ಯೋಗಮಾಯೆ ಅಥವಾ ಮಹಾಮಾಯೆ ಇವತ್ತು ಅವರ ಜನ್ಮದಿನ ದೇವಿ ಆದಿಶಕ್ತಿ ತಾಯಿ ಭೂಮಿಗೆ ಬಂದ ಈ ದಿನ ನಾವು ಈ ಶಕ್ತಿಶಾಲಿ ಯೋಗ ಮಾಯಾ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದರೆ ಮಾನಸಿಕ ಶಾಂತಿ ಮತ್ತು ಆರೋಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಸರ್ವಬಾಧೆಯಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿ ಹಾಗೂ ಸುಖ ಶಾಂತಿಯು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಜೊತೆಗೆ ಧನ ಸಂಪತ್ತು ವಿದ್ಯೆ ಸಾಹಸ ಹಾಗೂ ಸಮೃದ್ಧಿಯೂ ದೊರೆಯುತ್ತದೆ ಈ ಮಂತ್ರದಿಂದ ಸಿಗದೇ ಇರುವ ಫಲವೇ ಇಲ್ಲ ಆದರೂ ನಾನು ಕೆಲವು ಫಲಗಳನ್ನು ಹೇಳಲಿಕ್ಕೆ ಪ್ರಯತ್ನಪಟ್ಟಿದ್ದೇನೆ ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತಿನಿಂದ ಶುರು ಮಾಡಿ ನಲವತ್ತು ದಿನಗಳ ಕಾಲ ಪ್ರತಿದಿನ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಜೀವನ ಪೂರ್ತಿ ರಕ್ಷಣೆ ಸಿಗ್ತದೆ ಕೆಲವರ ಪ್ರಕಾರ ಯೋಗ ಮಾಯೆ ಶ್ರೀ ಯೋಗ ಯೋಗಶಕ್ತಿ ಹಾಗಾಗಿ ಯೋಗ ತಾಯಿಯನ್ನು ನಾರಾಯಣಿ ಹಾಗೂ ಮಹಾಲಕ್ಷ್ಮಿ ಎಂದು ಕೂಡ ಕರೆಯುತ್ತಾರೆ ಯೋಗ ತಾಯಿಯಿಂದಲೇ ಎಲ್ಲ ದೇವಿಯರು ಹುಟ್ಟಿರುವುದು ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಜನ್ಮ ನಕ್ಷತ್ರ ಯಾವುದು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ರೋಹಿಣಿ ನಕ್ಷತ್ರ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಪುಷ್ಪಲತಾ ಪುಷ್ಪಲತಾ ಅವರೇ ಈ ಮಂತ್ರವನ್ನು ನಲವತ್ತು ದಿನಗಳ ಕಾಲ ಪ್ರತಿದಿನ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ ಇವರಲ್ಲಿ ಯಾರು ಶ್ರೀಕೃಷ್ಣ ದೇವರ ಸಹೋದರಿ ಅಲ್ಲ ಎ ಏಕಾಂಗಾದೇವಿ ಬಿ ಉತ್ತರಾದೇವಿ ಸಿ ಸುಭದ್ರಾದೇವಿ ಡಿ ಯೋಗಮಾಯದೇವಿ ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಯೋಗಮಾಯ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಯೋಗಮಾಯ ಮಾತೆ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸೊಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं tamam. योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मिनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मिनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मिनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मिनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाये महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मिनारायणि नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा ॐ शृङ्गयोगमाय महालक्ष्मीनारायणी नमोस्तु ते ॐ ह्रीं योगमाये सर्वत्र रक्षणं देहि देहि स्वाहा